ओम पायः पृथिव्यां पाय ओषधे उपायो दिव्यन्तरिक्षे पयोधाः पयस्वदेहे प्रदिशः सन्तु मह्यम् ओम विष्णोरराकमसि विष्णोः श्रोत्रेष्ठो विष्णोः शूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा ओम मन्दिर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता नित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम चत्वारि शृङ्गात्रयो अस्य पादा द्वे शीरेखे सप्तहस्तादो अद्य त्रिधा बद्धो वृषभोरोरवेति महो देवो मर्त्यान् आविवेश नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आदित्यौरादितिरन्तरिक्षमदितिं माता सपिता सपुत्रः विश्वे देवा आदितिः पञ्चजना आदित्यर्जातमदित्यर्जनित्वम् आदिर्नाय द्वाय बलाय वर्चसे सुप्रजात्वाय सहसा अगो जीव शरदः शतम् यौ हौ शान्तिरन्तरिक्षस्थो शान्तिः पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिर्वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वतो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि शान्तिः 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 सुशान्तिर्भवतु शान्तिर्भवतु श्रीरस्तो कल्याणमस्तु शुभं भूयात्। अब श्री नर्मदा अष्टक का पाठ प्रारंभ होगा।